नमस्कारः। पुनस्मारणसत्रे भवतां सर्वेषां हार्दं स्वागतम्। गतपर्याये वयं द्वितीयाविभक्तेः एकवचनरूपाणि दृष्टवन्तः। इदानीं द्वितीयाविभक्तेः द्विवचनं बहुवचनं च पश्यामः। एकम् उदाहरणं स्वीकुर्मः। भारतीयाः किं किं पठन्ति? तर्हि पाठः, मन्त्रः, समाचारः, अध्यायः, वेदः। एते शब्दाः प्रथमाविभक्तौ सन्ति एकवचने। यदा वयम् उत्तरं दद्मः तदानीं द्वितीयाविभक्तेः प्रयोगं कुर्मः। तर्हि भारतीयाः पाठं पठन्ति, मन्त्रं पठन्ति, समाचारं पठन्ति, अध्यायं पठन्ति। एवमेव भारतीयाः वेदं पठन्ति। इदानीं द्विवचनं कथं? पाठौ, मन्त्रौ, समाचारौ, अध्यायौ, वेदौ। एते शब्दाः पुनः प्रथमाविभक्तौ द्विवचने वयं पूर्वमपि दृष्टवन्तः। तर्हि द्वितीयाविभक्तिः कथं? द्वितीयाविभक्तिरपि समाना भवति। भारतीयाः पाठौ पठन्ति, भारतीयाः मन्त्रौ पठन्ति, समाचारौ पठन्ति, अध्यायौ पठन्ति, वेदौ पठन्ति। इदानीं बहुवचनं पश्यामः। पाठाः, मन्त्राः, समाचाराः, अध्यायाः, वेदाः इति बहुवचनं वयं पूर्वं प्रथमाविभक्तौ दृष्टवन्तः। तर्हि द्वितीयाविभक्तौ कीदृशरूपाणि? भारतीयाः पाठान् पठन्ति, भारतीयाः मन्त्रान् पठन्ति, भारतीयाः समाचारान् पठन्ति, भारतीयाः अध्यायान् पठन्ति, भारतीयाः वेदान् पठन्ति। एवं प्रकारेण पाठं, पाठौ, पाठान्, मन्त्रं, मन्त्रौ, मन्त्रान्, समाचारं, समाचारौ, समाचारान्, अध्यायं, अध्यायौ, अध्यायान्, वेदं, वेदौ, वेदान् इत्येवं रूपेण द्वितीयाविभक्तेः पुल्लिङ्गशब्दानां रूपाणि वयं दृष्टवन्तः। एकवारं नपुंसकशब्दानामपि रूपाणि अवलोकयामः। कानिचन उदाहरणानि पश्यामः। बालकः खादति, किं करोति? खादति। छात्रः किं करोति? पठति। युवकौ किं कुरुतः? लिखतः। महिले किं कुरुतः? पश्यतः। गणेशः किं यच्छति? क्षम्यतां, गणेशः किं करोति? यच्छति। गायिकाः किं कुर्वन्ति? गायन्ति। इदानीम् एकं सामान्यं प्रश्नं वयं पृच्छामः। बालकः किं खादति? तर्हि उत्तरे वयं द्वितीयाविभक्तेः प्रयोगं कुर्मः। बालकः फलं खादति, छात्रः पुस्तकं पठति। युवकौ किं लिखतः? युवकौ पत्रं लिखतः। महिले किं पश्यतः? महिले दूरदर्शनं पश्यतः। समानं गणेशः मोदकं यच्छति, गायिकाः गीतं गायन्ति। एतेषामेव शब्दानां द्विवचनं फले, पुस्तके, पत्रे एवं प्रकारेण भवति। बहुवचनमपि फलानि, पुस्तकानि, पत्राणि, दूरदर्शनानि, मोदकानि, गीतानि एवं प्रकारेण फलं, फले, फलानि अर्थात् नपुंसकशब्देषु प्रथमाविभक्तेः रूपाणि, द्वितीयाविभक्तेः रूपाणि समानानि भवन्ति। फलं, फले, फलानि। तर्हि वयम् एवं
वाक्यानि वक्तुं शक्नुमः। बालकः फलं खादति, बालकः फले खादति, बालकः फलानि खादति। छात्रः पुस्तकं पठति, छात्रः पुस्तके पठति, छात्रः पुस्तकानि पठति। युवकौ पत्रं लिखतः, युवकौ पत्रे लिखतः, युवकौ पत्राणि लिखन्ति। महिले दूरदर्शनं पश्यतः, महिले दूरदर्शने पश्यतः, महिले दूरदर्शनानि पश्यतः। एवमेव गणेशः मोदकं यच्छति, गणेशः मोदके यच्छतः, गणेशः मोदके यच्छति, गणेशः मोदकानि यच्छति। गायिकाः गीतं गायन्ति, गायिकाः गीते गायन्ति, गायिकाः गीतानि गायन्ति। एवं प्रकारेण नपुंसकशब्दानां द्वितीया विभक्तिरूपाणि। इदानीम् आकारान्तस्त्रीलिङ्गशब्दानां द्वितीया विभक्तिरूपाणि पश्यामः। कविता, कथा, सूचना, वार्ता, गीता इत्येते शब्दाः प्रथमा विभक्तौ एकवचने वयं पूर्वं दृष्टवन्तः। एतेषामेव शब्दानां द्वितीया विभक्तिः भवति कवितां, कथां, सूचनाम् एवं प्रकारेण। अर्थात् छात्राः किं किं पठन्ति? तर्हि छात्राः कवितां पठन्ति, कथां पठन्ति, सूचनां पठन्ति, वार्तां पठन्ति, गीतां पठन्ति। द्विवचनं कविते, कथे, सूचने, वार्ते, गीते इति प्रथमा विभक्तौ रूपाणि दृष्टवन्तः। द्वितीया विभक्तौ अपि समानानि रूपाणि भवन्ति। कविते पठन्ति, कथे पठन्ति, सूचने पठन्ति, वार्ते पठन्ति, गीते पठन्ति। इदानीम् एकवारं बहुवचनम् अवलोकयन्तु। कविताः, कथाः, सूचनाः, वार्ताः, गीताः इति प्रथमा विभक्तेः बहुवचनरूपाणि वयं पूर्वं दृष्टवन्तः। समानरूपेण द्वितीया विभक्तौ अपि छात्राः कविताः पठन्ति, छात्राः कथाः पठन्ति, छात्राः सूचनाः पठन्ति, वार्ताः पठन्ति, गीताः पठन्ति। एवमेव कवितां, कविते, कविताः, कथां, कथे, कथाः, सूचनां, सूचने, सूचनाः, वार्तां, वार्ते, वार्ताः, गीतां, गीते, गीताः इति आकारान्त स्त्रीलिङ्गशब्दानां द्वितीया विभक्तिरूपाणि। इदानीम् ईकारान्त स्त्रीलिङ्गशब्दान् एकवारं पश्यामः। नगरी, नदी, मयूरी, नारी, देवी इत्येते शब्दाः प्रथमा विभक्तौ एकवचने सन्ति। इदानीम् एतेषामेव द्वितीया विभक्तिः नगरीं, नदीम् इत्येवं प्रकारेण भवति। तर्हि बालाः किं किं पश्यन्ति? बालाः नगरीं पश्यन्ति, नदीं पश्यन्ति, मयूरीं पश्यन्ति, नारीं पश्यन्ति, देवीं पश्यन्ति। द्विवचनं नगर्यौ, नद्यौ, मयूर्यौ, नार्यौ, देव्यौ इति प्रथमा विभक्तेः द्विवचनं। द्वितीया विभक्तेः अपि द्विवचनं समानं। बालाः नगर्यौ पश्यन्ति, बालाः नद्यौ पश्यन्ति, बालाः मयूर्यौ पश्यन्ति, बालाः नार्यौ पश्यन्ति, बालाः देव्यौ पश्यन्ति। इदानीम् एकवारं बहुवचनम् अवलोकयन्तु। नगर्यः, नद्यः, मयूर्यः, नार्यः, देव्यः इति प्रथमा विभक्तेः बहुवचनरूपाणि। किन्तु द्वितीया विभक्तेः बहुवचनरूपेषु
किञ्चित् भिन्नता अस्ति। कथं? बालाः नगरीः पश्यन्ति, बालाः नदीः पश्यन्ति, बालाः मयूरीः पश्यन्ति, बालाः नारीः पश्यन्ति, बालाः देवीः पश्यन्ति। तर्हि नगरीं, नगर्यौ, नगरीः इति द्वितीया विभक्तिः। नदीं, नद्यौ, नदीः, मयूरीं, मयूर्यौ, मयूरीः, नारीं, नार्यौ, नारीः, देवीं, देव्यौ, देवीः। एवं रीत्या वयम् अकारान्तपुल्लिङ्गशब्दानां, नपुंसकलिङ्गशब्दानाम्, आकारान्तस्त्रीलिङ्गशब्दानाम्, ईकारान्तस्त्रीलिङ्गशब्दानां च द्वितीया विभक्तिं सम्पूर्णतया दृष्टवन्तः। इतोपि कानिचन उदाहरणानि अस्माकं द्वितीयादीक्षा प्रथमादीक्षा पुस्तके, वाक्यव्यवहारपुस्तके उदाहरणानि सन्ति। तानि पुनरेकवारम् अवलोकयामः। धन्यवादाः। पुनर्मिलामः।